अवश्यं चेदेवं विज्ञेयं किं विज्ञेयम् अवश्यं चेदेवं विज्ञेयं प्रथमं पूर्वं धातुः उपसर्गेण युज्यते पश्चात् साधनेन इति स्वीकर्तव्यम् अथवा यस्त्वसौ धातूपसर्गयोः अभिसम्बन्धः तदाश्रितं कार्यं प्रथमं भवति तदाश्रितं कार्यं धातौ अन्तर्भवति तादृशधातुः साधनेन युज्यते इति अवश्यं वक्तव्यम् इति अर्थात् उपसर्गद्योत्यर्थेन प्रथमयोगः इत्येव एवञ्च अत्र पुस्तकरीत्या किं वक्तव्यम् यत्त्वसौ धातुपसर्गसम्बन्धः तम् अभ्यन्तरं कृत्वा धातुपसर्गयोः यः सम्बन्धः तदाश्रितं यद् कार्यं तस्य धातौ अन्तर्भाव्य पश्चात् साधनेन योगः इति वक्तव्यम् तदेव उच्यम् अवश्यं चेदेवं वक्तव्यम् यो ह्येवं मन्यते पूर्वं धातुः साधनेन युज्यते पश्चादुपसर्गेण इति यः तु केवलम् एवं मन्यते पूर्वं धातुः साधनेन युज्यते पश्चादुपसर्गेण भाष्यकारेणैव उक्तं पूर्वं धातुः साधनेन युज्यते पश्चादुपसर्गेण इत्युक्तम् अतः तदेव साधु इति यदि केनचित् उच्यते तर्हि तत्र दोषः प्रतिपद्यते अवश्यं चेदेवं विज्ञेयं यो ह्येवं मन्यते पूर्वं धातुः साधनेन युज्यते पश्चादुपसर्गेण इति तस्य आस्यते गुरुणा इत्यकर्मकः उपास्यते गुरुः इति केन सकर्मकः स्यात् केन कारणेन सकर्मकः स्यात् आस्यते गुरुः इत्युच्यते तत्र आस उपवेशने इति अकर्मकः धातुः उपास्यते गुरुः इत्युक्तौ तु उपासनारूपार्थस्य सकर्मकत्वं वर्तते तद् कथं स्यात् यदि धातुः पूर्वं साधनेन युज्यते पश्चादुपसर्गेण इत्युच्यते तर्हि अकर्मकस्य धातोः कथम् उपायित्वेन योगे सकर्मकत्वं स्यात् इति संशयः न संशयः तादृश अर्थवत्वं न स्यात् अतः किम् एव वक्तव्यम् उपसर्गद्योत्यस्य अर्थस्य उपसर्गयोगे कस्य अर्थवत्वं तद् धातावेव अभ्यन्तरीकृत्वा धातोरभ्यन्तरे धातोः धातोरेव वर्तते इति कृत्वा एवं साधनेन योगः पश्चात् उपसर्गेण योगः इति तत्र एवमपि वक्तुं शक्यते उपसर्गशब्दप्रयोगे एव बोद्धुः अर्थप्रतीतिः स्यात् अतः बोद्धुः बोधनाय उपसर्गशब्दस्य प्रयोगः वक्तृविषये तु तस्य ज्ञानमस्ति अत्र उपसर्गः वर्तते तस्य द्योत्यर्थत्वं वर्तते तादृशम् अर्थमपि धातौ अन्तर्भूय साधनेन युज्यते इति वक्तुः प्रथममेव बोधः वर्तते तद् बोधारं प्रति तस्य बोधाय कस्य योगः उपसर्गेण सम्बन्धः अत एव पश्चादुपसर्गेण सम्बन्धः उपसर्गशब्देन सम्बन्धः इति उक्तम् एवं च किम् आयातम् अत एव इत्युक्तौ पूर्वं धातुः अत एव उपसर्गस्य द्योत्यर्थत्वेव एतत् सर्वं उपपन्नं भवति उपसर्गस्य द्योत्यर्थत्वेव पूर्वं धातुः साधनेन युज्यते पश्चादुपसर्गेण अत्र उपसर्गद्योत्यर्थस्य धातौ अन्तर्भावयित्वा साधनेन अन्वयः पश्चात् उपसर्गेण उपसर्गशब्दस्य अर्थवत्वं नास्ति उपसर्गशब्दस्य बोध्यार्थवत्वं नास्ति इत्येतत् सर्वम् उपपन्नं भवति अतः अत एव इत्यस्य उपसर्गस्य द्योतकत्वादेव इत्यर्थः तत्र इदानीं संशयः उपसर्गद्योत्यर्थम् अथवा उपसर्गाश्रितं यद् कार्यं प्रतिष्ठते इत्युक्तं तद् धातौ अन्तर्भाव्य धातोः एव सः अर्थः इति मत्वा पश्चात् साधनेन योगः इत्युक्तम् इदानीम् उपसर्गयोगः नास्ति उपसर्गयोगं विना उपसर्गयोगः नास्ति उपसर्गशब्दयोगः नास्ति
उपसर्गशब्दयोगं विना कथं तादृशस्य अर्थस्य धातौ अन्तर्भावः वक्तुं शक्यते. तादृशम् अर्थं धातोरर्थत्वेन गृहीत्वा धातौ वर्तते इति गृहीत्वा पूर्वं साधनेन योगः इत्युक्तम्. इदानीम् उपसर्गस्य प्रयोगः नास्ति, उपसर्गः न प्रयुक्तः, उपसर्गशब्दः तत्र नास्ति. शब्दं विना कथम् अर्थबोधः. एवं च उपसर्गद्योत्यर्थस्य धातौ अन्तर्भावयित्वा इति वक्तुं कथं शक्यते इति चेत् तत्र वाक्यप्रतिकारः प्रमाणत्वेन उच्यते. हरिणाप्युक्तं धातो साधनयोगस्य भाविनः प्रक्रमाद्यथा धातुत्वं कर्मभावश्च तथा अन्यदपि दृश्यताम्. बुद्धिस्तादभिसम्बन्धात् तथा धातूपसर्गयोः अभ्यन्तरीकृतो भेदः पदकाले प्रकाशते इति. धातो साधनयोगस्य भाविनः प्रक्रमात् यथा धातुत्वं कर्मभावश्च तथा अन्यदपि दृश्यताम् इति. तत्र भाविनः भाविकाले भविष्यतः साधनयोगस्य साधनशब्दस्य कारकमित्यर्थः तत्प्रयुक्त कर्मादि कार्यं साधनयोगस्य प्रक्रमात् आश्रयणात् धातोः धातुत्वं तथा कर्मभावश्च कर्म कर्ता इत्यादि भावश्च यथा भवति तथा अन्यदपि दृश्यते. तथा अन्यदपि कश्चित् अत्र अन्यद इत्यनेन अत्र वक्ष्यमाणः उपसर्गः धातुः इत्यादीनां ग्रहणं तत्र उत्तरत्र अन्वेति. तद्वत् बुद्धिस्ताद् अभिसम्बन्धात् तथा धातूपसर्गयोः बुद्धिस्ताद् अभिसम्बन्धात् अभ्यन्तरीकृतो भेदः धातौ अभ्यन्तरीकृतः भेदः पदकाले प्रकाशते, पदप्रयोगकाले प्रकाशते, उपसर्गपदप्रयोगकाले प्रकाशते इत्यर्थः. एवम् उच्यते. धातोः भाविनः साधनयोगम् आश्रित्य धातोः धातुत्वम् इति. भाविनं कारकयोगम् आश्रित्य भाविनं साधनयोगम् आश्रित्य कारकयोगम् आश्रित्य धातोः धातुत्वम् इति. किम् अस्य अर्थः? भूवादयो धातवः इति सूत्रेण क्रियावाचिनः भ्वादयः धातुसंज्ञाः स्युः इत्युच्यते. क्रियावाचिनः भ्वादयः धातुसंज्ञाः स्युः इत्युच्यते. धातुपाठे तावत् भूसत्तायां येथवृद्धौ इत्यादि अर्थप्रदर्शनं च अर्वाचीनम् इत्युच्यते. भूधातुरेव धातुपाठे वर्तते. अर्थकथनम् अर्वाचीनं वा पाणिनेः वा अस्तु, तत्र अस्माकं न भेदः. तथा च भू इत्युच्यते, येथ इत्युच्यते, ष्ठ इति उच्यते इति तादृशः शब्दः तत्र उच्यते. तादृशशब्दस्य कथं धातुत्वं? क्रियावाचकत्वे सत्येव धातुत्वं. क्रियावाचकत्वे सति गणपठितत्वं धातुत्वं. क्रियावाचकत्वे सति गणपठितत्वं साधुत्वम्. इदानीं तत्र गणपठितत्वमात्रं वर्तते, तस्य क्रियावाचकत्वं नास्ति. क्रियावाचकत्वं कुत्र वर्तते? क्रिया नाम इयं क्रियापदवाच्या इति यदा अस्माकं बोधः भवति तदानीमेव तस्य क्रियात्वम्. इयं दृश्यमाना क्रिया इति अस्माकं बोधः यदा भवति तदानीमेव क्रियात्वं भवति इति दृश्यते. तदानीं तस्य क्रियात्वं वर्तते. तिष्ठति इत्युच्यते, तदानीं तस्य क्रियात्वं वर्तते. तथा च इयं क्रिया इति बोधः यदा जायते तदानीमेव तस्य क्रियात्वं.
तादृशक्रियात्वं कुत्र नास्ति। भू येध ष्ठ इत्यादि धातुपाठे नास्ति। तथा च भाविनं भाविनं साधनयोगम् आश्रित्य भाविनं साधनयोगं भू शब्दः तस्मात् लट् वर्तमाने लट् प्रथमपुरुषः एकवचनं ति प्रत्ययः कर्तरि शप् इत्यादि कर्तरि शप् गुणः अवादेशः भवति इति रूपमिति अस्माभिरुच्यते। तत्र भाविनं साधनयोगं तिपायोगः तिपायोगमाश्रित्य भवति इति क्रिया जायते। तदानीमेव भवति इति क्रिया जायते। सा च क्रिया भाविनी क्रिया। तां भाविनीं क्रियामाश्रित्य इदानीमेव अस्माभिः किमुच्यते। भाविनीं क्रियामाश्रित्य इदानीमेव भू इत्येतत् क्रिया भवति। तस्य धातुपाठे पाठः अस्ति, क्रियावाचकत्वं च अस्ति। अतः भू इति क्रिया इति अस्माभिरुच्यते। इदानीं क्रियावाचकत्वं नास्ति, क्रियावाचकत्वं भविष्यत्येव। एवञ्च भाविनं क्रियावाचकत्वम् इदानीमेव बुद्धिस्थीकृत्वा किमुच्यते। तत्र भुवादयो धातवः इति सूत्रेण भू इत्यादीनां भाविनं क्रियावाचकत्वम् आश्रित्य इत्यस्य बुद्धिस्थं कृत्वा इदानीमेव पूर्वमेव तस्य धातुत्वम् उच्यते। भाविनं क्रियावाचकत्वं बुद्धौ दृष्ट्वा इदानीमेव किमुच्यते, तस्य धातुत्वमस्ति इति उच्यते। एवं कर्मभावश्च धातुत्वं भवति। पुनः तत्र धात्वर्थव्यापारव्यधिकरणं फलं वर्तते, फलवाचकस्य फल आश्रयस्य कर्मत्वं वर्तते इत्यादिकं सर्वं भाविनं साधनयोगम् आश्रित्य क्रियते। भाविनं साधनयोगम् आश्रित्य क्रियते। अत्र कर्म इत्युक्तत्वात् उदाहरणान्तरमपि वर्तते। अत्रैव वर्तते। तद्वत् एवं कारणयोगादिकं यदा पश्चात् विद्यमानं कारणयोगमाश्रित्य यथा धातुत्वम् इदं कर्म इत्यादि बोधश्च भवति, तद्वत् अन्यदपि दृश्यते। किमन्यत्? बुद्धिस्ताद् अभिसम्बन्धात् तथा धातूपसर्गयोः बुद्धिस्ताद् अभिसम्बन्धात् धातु उपसर्गयोः धातुना उपसर्गेण सह योगः बुद्धिस्थः प्रथमं भवति। बुद्धिस्ताद् धातोः उपसर्गेण अभिसम्बन्धः बुद्धिस्ताद् अभिसम्बन्धात् तथा धातुपसर्गयोः अभ्यन्तरीकृतो भेदः भेदः सकर्मकत्वम् अकर्मकत्वम् इत्यादि भेदः अभ्यन्तरीकृतः अर्थभेदः सकर्मकत्वकर्मकत्वादि भेदः सर्वं कुत्र अन्तर्भावयित्वा अभ्यन्तरीकृतः। कुत्र अभ्यन्तरीकृतः? धातावेव अभ्यन्तरीकृतः पदकाले प्रकाशते, उपसर्गप्रयोगकाले प्रकाशते, उपसर्गशब्दप्रयोगे प्रकाशते। एवञ्च किमुक्तम्? ये अस एध इत्यादि धातूनां कथं धातुत्वं भुवादयो धातवः इति सूत्रेण धातुत्वं कीदृशानां केन सूत्रेण धातुत्वमुच्यते? धातुपाठपठितत्वे सति क्रियावाचकत्वं येषां तेषामेव क्रियात्वं तेषामेव धातुत्वम् उच्यते। गणपठितत्वे सति क्रियावाचकत्वं येषां तेषामेव धातुत्वम् उच्यते। धातुपाठे पठनकाले तेषां क्रियावाचकत्वं नास्ति। अतः क्रियावाचकत्वं पश्चात् भविष्यति इति मत्वा पश्चात् भाविनं क्रियावाचकत्वम् आश्रित्य इदानीमेव धातुपाठे पठनकाले एव किमुच्यते? धातुत्वम् उच्यते। भाविनं क्रियायोगमाश्रित्य इदानीमेव पाठकाले एव तेषां धातुत्वम् उच्यते। तद्वत् सन्निप्रत्ययोपि तत्र अस्ति इति मन्ये। तद्वदत्र धातुपसर्गयोः कार्ये उपसर्गाश्रितम् उपसर्गस्य द्योत्यः यः अर्थः
തദാശ്രയം കാര്യം തദാശ്രയം കാര്യം സകർമ്മകത്വം അകർമ്മകത്വം ഇത്യാദി കാര്യം അഥവാ അർത്ഥഭേദ ഗതിനിവൃത്തി ഗതി ഇത്യാദി അർത്ഥഭേദ തത്സർവം ഉപസർഗപ്രയോഗകാലേ ഏവ ഭവതി. ഇദാനീം ഉപസർഗപ്രയോഗः നാസ്തി. യഥാ തത്ര ത്രിപാദീനാം പ്രയോഗः നാസ്തി ഇത്യുക്തം തദ്വത് അത്ര ഉപസർഗാണാം പ്രയോഗः നാസ്തി. തഥാപി ഉപസർഗഗതः യः അർത്ഥവിശേഷः യः ദ്യോത്യർത്ഥः തം ദ്യോത്യർത്ഥം ധാതൗ അഭ്യന്തരീകൃത്യ ധാതൗ അഭ്യന്തരം കൃത്വ ധാതൗ സന്നിവേശ്യ ഇദാനീം ധാതോരേവ താദൃശः അർത്ഥः. കീദൃശः അർത്ഥः? ഉപ ഇതി ഉപസർഗയോഗേ യാദൃശം ഉപാസ്യതേ ഇതി യാദൃശः അർത്ഥः കർമ്മത്വരൂപാർത്ഥः കർമ്മണി പ്രയോഗः ധാതോः സകർമ്മകത്വം ഇത്യാദി തത്സർവം ധാതോരർത്ഥത്വേന. അതः ധാതുരേവ സകർമ്മകः. കസ്യ അർത്ഥമാദായ? ഉപസർഗസ്യ ദ്യോത്യർത്ഥം ആദായ. താദൃശം കാര്യം സർവം ധാതോരേവ ഇതി ബുദ്ധിസ്ഥീകൃത്യ അത്ര ഉച്യത്തെ. ബുദ്ധൗ കൃത്വാ കാര്യം താവത് ഭവതി. സകർമ്മകത്വം അകർമ്മകത്വം അർത്ഥഭേദः ഇത്യാദി കാര്യം താവത് ഭവതി. പശ്ചാത് ഉപസർഗേണ യോഗः. കീദൃശ കിമർത്ഥം ഉപസർഗേണ യോഗः? ബോധുഃ ജ്ഞാനായ ഉപസർഗേണ യോഗः. വക്തുഃ തു ഉപസർഗദ്യോത്യർത്ഥസ്യ ബുദ്ധിസ്തത്വം വർത്തതെ. തം ബുദ്ധിസ്തത്വം അർത്ഥം ധാതൗ അന്തർഭാവയതി. ധാതോരേവ സഹ അർത്ഥഃ ഇതി വദതി. തദനന്തരം ശ്രോതॄണാം ബോധായ കസ്യ പ്രയോഗः? ഉപസർഗസ്യ പ്രയോഗः ഇതി. ബുദ്ധി അതായത് ബുദ്ധിസ്ഥാത് അഭിസംബന്ധാത്. ബുദ്ധിസ്ഥാത് ഉപസർഗദ്യോത്യർത്ഥേന സഹ അഭിസംബന്ധാത്. അസ്യ അർത്ഥഃ ഗ്രന്ഥകാരേണേവ അർത്ഥഃ ഉച്യത്തെ. അസ്മാഭിः ഉക്തമേവ. അസ്യ അർത്ഥഃ യഥാ ഭാവി സാധന സംബന്ധ ആശ്രയേണ ക്രിയാവാചിത്വം ആശ്രിത്യ ധാതുസഞ്ജ ഉച്യത്തെ. ഭാവി സാധന സംബന്ധ ആശ്രയേണ ഭാവി കാലേ സാധനേന യോഗः ഭവതി. താദൃശ സാധനേന യോഗാശ്രയണേന ക്രിയാവാചിത്വം. സാധനേന ഉക്തമേവ. സാധനേന യോഗേ ഏവ ക്രിയാവാചകത്വം. ഭൂ ഇത്യസ്യ ത്രിപാദിന യോഗേ ഏവ ഭവതി ഇതി ക്രിയാവാചകത്വേ സിദ്ധേ ഏവ ഇയം ക്രിയ ഇതി ബോധഃ യഥാ ഭവതി തദൈവ ക്രിയാവാചകത്വം. തം ക്രിയാവാചകത്വം ആശ്രിത്യ പൂർവമേവ ധാതുസഞ്ജ ഉച്യത്തെ. യഥാ ച സൻ പ്രത്യയേ ചികീർഷത്തെ ഭാവി ഇഷികർമ്മത്വം ആശ്രിത്യ ഉപക്രമേ ഏവ ഇഷികർമ്മത്വം ഉക്തം. ധാതോഃ കർമ്മണഃ സമാനകർതൃകാദിച്ഛായാം വാ ധാതോഃ കർമ്മണഃ സമാനകർതൃകാത് ഇച്ഛായാം വാ ഇതി ധാതോഃ സന് പ്രത്യയഃ വിധീയത്തെ. ഇഷികർമ്മത്വം ഇഷികർമ്മണഃ ഇച്ഛാകർമ്മണഃ സന് പ്രത്യയഃ വിധീയത്തെ. പിപഠിഷതി ഇത്യാദി. പഠിതം ഇച്ഛ പിപഠിഷ ഇതി സന് പ്രത്യയഃ ഭവതി. തഥാ ച ഇഷികർമ്മത്വമേവ സന് പ്രവൃത്തൗ ബീജം. കിന്തു ഇച്ഛാ കസ്യ അർത്ഥഃ? സന് പ്രത്യയസ്യേവ അർത്ഥഃ. സന് പ്രത്യയ അഭാവേ ഇച്ഛാവാചകത്വം നാസ്തി. ഇച്ഛാവാചകത്വേ സത്യേവ കിം ഭവതി? സന് പ്രത്യയഃ ഭവതി. ഏവം തത്രാപി ഭാവിനം ഇഷികർമ്മത്വം ഇദാനീമേവ ധാതൗ അന്തർഭാവ്യ കിമുച്യത്തെ? ഇഷികർമ്മണി സന് ഭവതി ഇതി ഉച്യത്തെ. ധാതോഃ കർമ്മണഃ സമാനകർതൃകാദിച്ഛായാം വാ ഇതി കർമ്മണഃ ഇഷികർമ്മണഃ സന് വിധീയത്തെ. ഇഷികർമ്മത്വം സന് പ്രത്യയ അനന്തരമേവ സിദ്ധ്യതി. അതഃ പശ്ചാത് ഭാവിനം ഇഷികർമ്മത്വം പ്രക്രമേ ഏവ സന് വിധാനകാലേ ഏവ അന്തർഭാവയിത്വാ സൂത്രേണ സന് പ്രത്യയഃ വിധീയത്തെ ഇത്യർത്ഥഃ. യഥാ ച സന് പ്രത്യയേ ചികീർഷിതേ ഭാവി ഇഷികർമ്മത്വം ആശ്രിത്യ ഉപക്രമേ ഏവ ഇഷികർമ്മത്വം ഉക്തം.
तथा भावि उपसर्गसम्बन्धाद् उपक्रमे एव विशिष्टक्रियावाचकत्वं दृश्यताम् इति। तथा भावि उपसर्गसम्बन्धं भावि उपसर्गसम्बन्धे यः अर्थः सिद्ध्यति तादृशार्थं धातोरेव इति इदानीं पश्यत इदानीं दृश्यताम् इति। इदानीं तादृशार्थः कीदृशार्थः उपसर्गयोगे यः अर्थः भवति तादृशार्थः इदानीमेव कुत्र वर्तते धातौ वर्तते इति मत्वा इति बुद्धिस्थीकृत्य इदानीमेव तस्य किमुच्यते सकर्मकत्वादि कार्यम् उच्यते इति। धातुपसर्गयोः सम्बन्धं बुद्धिविषयीकृत्य बुद्धिस्थात् इत्यस्य अर्थः बुद्धिविषयीकृत्य उपसर्गार्थकृतो विशेषो धातुनैव अभ्यन्तरीकृत्य धातोरेव अयमर्थः धातौ अन्तर्भूतः इति कृत्वा पदकाले पदप्रयोगकाले उपसर्गसम्बन्धे पदप्रयोगकाले उपसर्गस्य प्रयोगे प्रथमं धातोः साधनेन सम्बन्धं तदनन्तरम् उपसर्गेण सम्बन्धे उपसर्गशब्देन सम्बन्धे प्रकाशते द्योतकत्वमेव निपातस्य ततः उपसर्गशब्दयोगे एव निपातशब्दयोगे एव तादृशः अर्थः प्रकाशते। अर्थः पूर्वमेव धातौ वर्तते गमनरूप अर्थः पूर्वमेव ष्ठा इति धातौ वर्तते स्थाधातौ वर्तते तदा कदा प्रकाशते उपसर्गशब्दयोगे एव प्रकाशते तदेव उपसर्गस्य द्योतकत्वं निपातस्य द्योतकत्वं। यथा ध्वनिभिः स्फोटः अभिव्यञ्जते तद्वत् इति लघुमञ्जूषायाम् उक्तं। यथा नादैः ध्वनिभिः स्फोटः अभिव्यज्यते तद्वत् निपातेन धात्वर्थः अभिव्यज्यते। अर्थः पूर्वमेव धातौ वर्तते तस्य अभिव्यञ्जकत्वमेव कस्य वर्तते उपसर्गस्य अथवा निपातस्य वर्तते इति शेषः। उपसर्गयोगात् प्रागेव तदेव उच्यते उपसर्गयोगात् प्रागेव धातुनैव उपसर्गार्थविशिष्टः स्वार्थः उच्यते। धातुना एव उपसर्गार्थविशिष्टः अर्थः उच्यते। तथा च ष्ठा प्रतिनिवृत्तौ इत्युक्तौ प्रतिनिवृत्तिरूपः अर्थः तेन सह प्रस्थानरूपः अर्थः उभयमपि तत्र वर्तते स्थाधातौ एव वर्तते न अभिव्यज्यते। इति उपसर्गयोगे तु तस्य अभिव्यक्तिः भवति इत्यर्थः। धातुनैव उपसर्गविशिष्टः स्वार्थः उच्यते इति तात्पर्यम्। पूर्वं धातुः उपसर्गेण इति तु तदर्थस्य धात्वर्थ अन्तर्भावात् व्यवहारः। तदानीं कः संशयः पूर्वं धातुः उपसर्गेण युज्यते पश्चात् साधनेन इत्यस्य कोऽर्थः इति चेत् तद् पूर्वं धातुः तादृशः अर्थः उपसर्गद्योत्यः यः अर्थः तेन सह धातोः पूर्वम् अन्वयः इत्यर्थः। एवं च अस्माभिः एवं वक्तुं शक्यते। प्रथमं तावत् उपसर्गद्योत्यर्थेन सह धातोः योगः पश्चात् साधनेन योगः। तद् किमुच्यते पूर्वं धातुरुपसर्गेण युज्यते पश्चात् साधनेन इत्युच्यते। पश्चात् धातोः उपसर्गशब्देन योगः तद् केन उच्यते पूर्वं धातुः साधनेन युज्यते पश्चात् उपसर्गेण इत्यस्य अर्थः। एवञ्च पूर्वं धातुः उपसर्गेण योगः पश्चात् साधनेन इत्यस्य उपसर्गद्योत्यर्थेन इत्यर्थः। पूर्वं धातुः साधनेन युज्यते पश्चात् उपसर्गेण इत्यस्य तु उपसर्गशब्देन इत्यर्थः। तथा च सर्वस्यापि साधुत्वं वर्तते। अत्र हरिणा उक्तः कः इति चेत् यथा धातोः धातुपाठकाले क्रियायोगः नास्ति तथापि किमुच्यते भाविनं क्रियायोगमाश्रित्य इदानीमेव धातुत्वम् उच्यते। सन्निवृत्तस्य इदानीं
इषिकर्मत्वं नास्ति, सन्निवृत्ते विहित एव तस्य इषिकर्मत्वम्। अतः भाविनम् इषिकर्मत्वमाश्रित्य इदानीमेव विधानकाले एव इषिकर्मत्वम् उच्यते। तद्वदत्रापि भाविनम् उपसर्गयोगम् आश्रित्य यत् धातोः यत् कार्यं भवति तद् इदानीम् उपसर्गाभावेऽपि उच्यते इति। उपसर्गाभावेऽपि उपसर्गशब्दयोगं विना अपि उच्यते। धातावेव सः अर्थः वर्तते इति अस्माकं बुद्धिः। उपसर्गशब्दयोगे यः अर्थः तादृश अर्थः इदानीं धातावेव वर्तते इति अस्माकं बुद्धिः। श्रोतृबोधाय तु पश्चात् उपसर्गाणां प्रयोगः इति भाविनम् अर्थमाश्रित्य इदानीमेव प्रयोगः भवति इति समर्थितम्। एवं सामान्येन निपातानां द्योतकत्वमेव इत्युक्त्वा अत्र पक्षान्तरमपि वर्तते, तद् अन्ते वक्ष्यामि। सामान्येन निपातानां द्योतकत्वमेव इत्युक्त्वा केषाञ्चित् निपातानाम् अर्थः प्रत्येकम् अत्र उच्यते। केषाञ्चित् निपातानाम् अर्थः प्रथमं तावत् इवेति निपातस्य अर्थः उच्यते। चन्द्र इव मुखम् इत्यादौ चन्द्रपदस्य स्वसदृशे अप्रसिद्धा शक्तिरेव लक्षणा ननिवयुक्तम् अन्यसदृशाधिकरणे इति न्यायात्। इव पदं ताल्पर्यग्राहकम्। ताल्पर्यग्राहकत्वं च स्वसमभिव्याहृतपदस्य अर्थान्तरशक्तिद्योतकत्वम् इति आगतम्। इव निपातस्य द्योतकत्वम्। चन्द्र इव मुखम् इत्यादौ चन्द्रपदस्य स्वसदृशे अप्रसिद्धा शक्तिः। चन्द्रपदस्य स्वसदृशे चन्द्रसदृशे अप्रसिद्धा शक्तिः। अप्रसिद्धशक्तिरेव नैयायिकैः लक्षणम् इति उच्यते। वैयाकरणानां मते अप्रसिद्धशक्तिः, नैयायिकादीनां मते लक्षणम्। तथा च मुखञ्चन्द्रः इत्यत्र चन्द्रपदं चन्द्रसदृशे लाक्षणिकम् अथवा अप्रसिद्धशक्तियुक्तम्, अप्रसिद्धशक्तम् इति। तत्र किं निदानम् इति चेदुच्यते ननिवयुक्तम् अन्यसदृशाधिकरणे इति न्यायात्। ननिवयुक्तम् अन्यसदृशाधिकरणे तथा हि अर्थावगतिः इति सम्पूर्णन्यायः। ननिवयुक्तम् अन्यसदृशाधिकरणे तथा हि अर्थावगतिः। अधिकरणशब्दस्य अत्र अर्थः इत्येव अर्थः। ननिवयुक्तं नन्य च इव च ननिवौ तद्युक्तं, नन्युक्तम् इवयुक्तं च, नन्युक्तम् इवयुक्तं च अन्यसदृशम्। अन्यसदृशम् इत्यर्थे वर्तते। अन्यसदृश अधिकरणे अन्यसदृशम् इत्यर्थे वर्तते। नन्ययुक्तं पदम् इवयुक्तं पदं च अन्यसदृशम् इत्यर्थे वर्तते। तथा हि अर्थावगतिः। तथैव तावत् लोके अर्थबोधः भवति। नन्ययुक्तस्य इवयुक्तस्य च शब्दस्य अन्यसादृश्यबोधकत्वं तावत् लोके दृश्यते। अतः नन्ययुक्तम् इवयुक्तं च तद्भिन्नत्वे सति तत्सदृशम् इत्यर्थं बोधयति इति। अत एव चन्द्रपदस्य स्वसदृशे अप्रसिद्धा शक्तिः इत्युक्तम्। अत्र न्यायेन इदं सिद्ध्यति नन्युक्तम् इवयुक्तं च तद् भिन्नं भवति। प्रसिद्धार्थः यः ततो भिन्नत्वे सति तत्सदृशार्थे वर्तते इति। प्रसिद्धार्थः कः? प्रसिद्धार्थः यः तस्मात् भिन्ने तत्सदृशार्थे वर्तते इति न्यायस्य अर्थः। एवं च अत्र नन्युक्तम् अत्र इवयुक्तं पदं चन्द्रः इति। चन्द्र इव मुखं दृश्यते इत्यत्र चन्द्र इव मुखम् इत्यत्र चन्द्रपदम् इवयुक्तं पदं तस्य प्रसिद्धचन्द्रपदार्थ भिन्नत्वे चन्द्रसदृशम् इत्यर्थः। प्रसिद्धचन्द्रपदार्थ भिन्नत्वे चन्द्रसदृशम् इत्यर्थः। तथा च
मुख चन्द्रः चन्द्रैव मुखम् इत्यादौ चन्द्रसदृशं मुखम् इति अर्थबोधः। चन्द्रैव मुखम् इत्यादौ चन्द्रपदस्य स्वसादृश्ये चन्द्रसदृश्ये अप्रसिद्धा शक्तिः। नान्यव उक्तम् अन्यसदृशाधिकरणे तथा हि अर्थावगतेः इति न्यायात्। इदं पदं तात्पर्यग्राहकम्। एवञ्च चन्द्रपदमेव चन्द्रपद सदृशे लाक्षणे चन्द्रसादृशे लाक्षणिकम् इति चेत् चन्द्रपदमेव चन्द्रसदृशे लाक्षणिकम् इति चेत् चन्द्रपद उच्चारणेनैव किं सिद्ध्यति? चन्द्रसदृशः इत्यर्थः सिद्ध्यति। एवञ्च इव शब्दस्य किं प्रयोजनम् इति चेत् इव इति निपातः। निपातस्य किमस्ति? अर्थद्योतकत्वम् अस्ति। कः अत्र? तदेव अत्र तात्पर्यग्राहकत्वम् इत्युच्यते। इव शब्दस्य तु तात्पर्यद्योतकत्वम्। मुखं चन्द्रः इत्युच्यते। मुखं चन्द्रो न भवति इति अस्माकं ज्ञानं वर्तते। अतः मुखं चन्द्रः इत्युक्तावेव कीदृशप्रतीतिः भवति? चन्द्रसदृशः इत्यर्थप्रतीतिः भवति। तस्य द्योतकत्वमेव तेन क्रियते, इव इत्यनेन क्रियते। तस्य अतः इव इति निपातस्य द्योतकत्वम् इति। इव पदं तात्पर्यग्राहकम्। तात्पर्यग्राहकत्वं च स्वसमभिव्याहृतपदस्य अर्थान्तरशक्ति द्योतकत्वम्। तात्पर्यग्राहकत्वं च स्वसमभिव्याहृतपदस्य इव इति समभिव्याहृतपदस्य चन्द्रपदस्य अर्थान्तरशक्ति द्योतकत्वम्। अर्थान्तरशक्ति द्योतकत्वम्। अर्थान्तरशक्तिः चन्द्रः न प्रसिद्धचन्द्रः अपि तु चन्द्रसदृश एव इत्यस्य द्योतकत्वम् इव इत्यनेन क्रियते। मुखं चन्द्रः इत्युक्तौ चन्द्रपदमेव चन्द्रसदृशे लाक्षणिकं भवति। तत्र इव शब्दस्तु चन्द्रगतं लाक्षणिकं चन्द्रसदृशम् इत्यर्थः इति अर्थं द्योतयति, प्रकाशयति, बोधयति। तदेव तात्पर्यग्राहकत्वम् इत्युच्यते। तथा च तात्पर्यग्राहकत्वं स्वसमभिव्याहृत स्व इत्यनेन अत्र इव इति निपातः उच्यते। स्व इव इति निपातः। तत्समभिव्याहृतं पदं चन्द्रपदं। तस्य अर्थान्तरे भिन्नार्थे न प्रसिद्धचन्द्रः अपि तु चन्द्रसदृशः इति भिन्नार्थे शक्तिद्योतकत्वम् इति आगतं लब्धम् इत्यर्थः। आगतम् इव निपातस्य द्योतकत्वम्। इव निपातस्य द्योतकत्वम् आगतम् इत्यर्थः। एवं प्रकारेण उक्तप्रकारेण इव निपातस्य द्योतकत्वम् आगतम्। नान्युक्तमपि वर्तते। नान्युक्तम् अब्राह्मणः इत्यादौ ब्राह्मणभिन्नत्वे सति ब्राह्मणसदृशः इत्यर्थः भवति। अब्राह्मणः इत्यस्य न ब्राह्मणः अब्राह्मणः इत्युक्तौ अयं ब्राह्मणो न भवति, ब्राह्मणसदृश एव भवति इति अर्थः पश्चात् वक्ष्यते। निपातस्य द्योतकत्वं यत्तु तत्रापि पूर्वपक्षः यत्तु इवार्थः सादृश्यं तत्र प्रतियोग्यनुयोग्यभावेनैव चन्द्रमुखयोः अन्वयोपपत्तौ किं लक्षणया। यत्तु इवार्थः सादृश्यं तत्र प्रतियोग्यनुयोग्यभावेन चन्द्रमुखयोः अन्वयोपपत्तौ किं लक्षणया इति। अत्र पूर्वपक्षः नैयायिकानां मते निपातानां वाचकत्वमेव न द्योतकत्वम्। उपसर्गेतरनिपातानाम् इव इत्येतद् निपातः उपसर्गेतरनिपातः, अतः तस्य वाचकत्वमेव अस्तु। इवार्थः सादृश्यम्। इव इति निपातस्य वाच्यर्थः भवति सादृश्यम् इति। तस्मिन् सादृश्ये प्रतियोग्यनुयोग्यभावेनैव चन्द्रमुखयोः अन्वयः। चन्द्रशब्दस्य प्रतियोगित्वसम्बन्धेन मुखशब्दस्य अनुयोगित्वसम्बन्धेन च तादृशे सादृश्ये अन्वयः अस्तु।
इव शब्दः सादृश्यवाचकः इव शब्दस्य सादृश्यम् अर्थः चन्द्रस्य तत्र प्रतियोगितासम्बन्धेन मुखस्य च अनुयोगितासम्बन्धेन च सम्बन्धेन च अन्वयः अस्तु। तथा च लक्षण अप्रसिद्धशक्तिः वा न स्वीकर्तव्या इति लाघवं वर्तते। चन्द्रप्रतियोगिता सादृश्यवान् मुखं सादृश्यवत् मुखम् इत्यर्थः सिद्ध्यति। चन्द्रप्रतियोगिका सादृश्यवत् मुखम् इत्यर्थश्च सिद्ध्यति इति। एवञ्च लक्षणा न स्वीकर्तव्या इति लाघवम्। तथा च चन्द्रप्रतियोगिका सादृश्याश्रयो मुखमिति बोधः। चन्द्रप्रतियोगिका चन्द्रप्रतियोगिकः यद् सादृश्यं तादृशस्य सादृश्यस्य आश्रयं भवति मुखम् इति अर्थबोधः जायते। तथा च लक्षणा न स्वीकर्तव्या इति लाघवम्। तन्न चन्द्र इव मुखं दृश्यते चन्द्रमिव मुखं पश्यामि इत्यादौ चन्द्रपदस्य मुखरूपकर्म सामानाधिकरण्य अभावात् उक्तानुक्तत्वप्रयुक्त विभक्ति अनापत्तेः षष्ट्यापत्तेश्च। चन्द्र इव मुखं दृश्यते चन्द्रमिव मुखं पश्यामि इत्यादि इष्टरूपं न इष्टप्रयोगः न सिद्ध्यति इति दोषः। कुतः इष्टप्रयोगः न सिद्ध्यति? मुख चन्द्रयोः सामानाधिकरण्येन अन्वयः न भवति। मुखरूप कर्म सामानाधिकरण्य अभावात् चन्द्रपदार्थस्य मुखरूपकर्म सामानाधिकरण्य अभावात् चन्द्रपदार्थस्य मुखपदार्थेन सह सामानाधिकरण्य अन्वयः न भवति। सामानाधिकरण्येन अन्वय अभावात् उक्तानुक्त अभिहित अनभिहित विचारे वैपरीत्यं स्यात्। तथा च इष्टप्रयोगः न सिद्ध्यति इति। चन्द्र इव मुखं दृश्यते चन्द्रम् इव मुखं पश्यामि इति इष्टप्रयोगः न सिद्ध्यति इति। इदमत्र वक्तव्यम्। चन्द्र इव मुखं दृश्यते इत्यत्र दृश्यते इति तङ् तेन च कर्म अभिहितः। तथा च मुखपदे यद् मुखस्य यद् कर्मत्वं तद् दृश्यते इति तङ् अभिहितः। अतः मुखशब्दात् द्वितीया न भवति। मुखशब्दात् द्वितीया न भवति। मुखमिति श्रुते प्रथमो वा द्वितीया वा इति संशयः अत्र प्रथम एव। अतः मुखशब्दात् द्वितीया न भवति। तत्सामानाधिकरण्येन तद्विशेषणत्वात् चन्द्रशब्दादपि प्रथम एव भवति। चन्द्र इव मुखं दृश्यते इति। तत्र उक्तार्थस्वीकारे सादृश्ये चन्द्रमुखयोः प्रतियोगितासम्बन्धेन अनुयोगितासम्बन्धेन च अन्वयः भवतु इति स्वीकारे चन्द्रस्य सादृश्ये विशेषणत्वेन अन्वयः। चन्द्रस्य सादृश्ये विशेषणत्वेन अन्वयः। अतः तत्र इव शब्दस्य विशेषणत्वेन अन्वयो न स्यात्। चन्द्रशब्दे इव शब्दस्य तत्र चन्द्रशब्दे मुखशब्दस्य विशेषणत्वं न स्यात्। चन्द्रमुखयोः विशेषणविशेष्यभावेन अन्वयः न स्यात्। विशेषणविशेष्यभावेन अन्वयाभावात् सामानाधिकरण्यं न स्यात्। सामानाधिकरण्य अभावे यद्यपि मुखशब्दस्य कर्मत्वमुक्तं तथापि चन्द्रशब्दस्य कर्मत्वं न उक्तं। मुखशब्दस्य कर्मत्वे उक्तेपि चन्द्रशब्दस्य कर्मत्वं न उक्तम् इत्यतः चन्द्रशब्दात् द्वितीया प्राप्तिः। द्वितीय उदाहरणे तु मुखम् इव चन्द्रम् इव मुखं पश्यामि। तत्र पश्यामि इति तिपा कर्ता अभिहितः।
कर्म तु न अभिहितः। अतः मुखस्य कर्मत्वं, मुखस्य कर्मत्वात् द्वितीया विभक्तिः। तत् सामानाधिकरण्येन चन्द्रशब्दादपि द्वितीया विभक्तिः। चन्द्रम् इव मुखं पश्यामि इति पूर्वोक्तरीत्या प्रतियोगितासम्बन्धेन अनुयोगितासम्बन्धेन वा अन्वये चन्द्रशब्दस्य सादृश्ये अन्वयः, चन्द्रशब्दस्य सादृश्ये विशेषणत्वेन अन्वयः, तस्य मुखशब्दे विशेषणत्वेन अन्वयो न स्यात्। मुखशब्दे विशेषणत्वेन अन्वयाभावे मुखशब्दस्य मुखस्य यद्यपि कर्मत्वम् अभिहितं, मुखशब्दस्य कर्मत्वं न अभिहितं, तिप् प्रत्ययेन कर्तुः एव अभिधानं, कर्मणः अभिधानं नास्ति। अतः मुखस्य कर्मत्वं न अभिहितं, मुखस्य कर्मत्वं न अभिहितं। तथापि चन्द्रस्य कर्मत्वं न अभिहितमिति वक्तुं न शक्यते। तद् अभिहितमेव स्यात्। कुतः? चन्द्रशब्दस्य अत्र मुखपदार्थे अन्वयः नास्ति। चन्द्रपदार्थस्य मुखपदार्थे विशेषणेन अन्वय अभावात् तयोः सामानाधिकरणं न आवश्यकम्। मुखस्य कर्मत्वं यद्यपि न उक्तं तथापि चन्द्रस्य कर्मत्वम् उक्तमेव स्यात्। न उक्तमिति वक्तुं न शक्यते, उक्तमेव स्यात्। तदानीं च उक्तत्वात् प्रथमा स्यात्। चन्द्र इव मुखं पश्यामि इति अनिष्टप्रयोग आपत्तिः, तथा च वैपरीत्यं स्यात्। कथं तत्र वस्तुतः तत्र बोधः मुख इव चन्द्र इव मुखं दृश्यते, चन्द्र इव मुखं दृश्यते। तत्र दृश्यते इति तङ् आत्मनेपदं, तेन कर्म अभिहितं, तथा च मुखस्य कर्म अभिहितं। मुखस्य अभिहितत्वात्, कर्मणः अभिहितत्वात् मुखविशेषणः चन्द्रादपि चन्द्रस्यापि कर्मत्वम् अभिहितं। मुखस्य कर्मत्वम् अभिहितं, मुखविशेषणं भवति चन्द्रः, चन्द्रस्यापि कर्मत्वम् अभिहितम्। अतः चन्द्रशब्दादपि प्रथमा भवति चन्द्र इव मुखं दृश्यते इति। चन्द्रम् इव मुखं पश्यामि इत्यत्र तु पश्यामि इति तिङ् कर्ता एव अभिहितः, कर्म न अभिहितः। अतः मुखशब्दात् द्वितीया भवति, मुखशब्दात् द्वितीया भवति। तद्विशेषणत्वेन चन्द्रशब्दादपि द्वितीया भवति। चन्द्रम् इव मुखं पश्यामि इति एवं व्यवस्था तत्र वर्तते। एवम् अभिधान अनभिधान व्यवस्था, प्रयोगव्यवस्था च तत्र वर्तते। यदि इव शब्दस्य सादृश्य वाचकत्वं चन्द्रस्य मुखस्य च सादृश्ये प्रतियोगि अनुयोगी भावेन अन्वयः इत्युक्तौ तु आद्य उदाहरणे चन्द्र इव मुखं दृश्यते इत्युदाहरणे मुखस्य कर्मत्वे उक्तेपि चन्द्रस्य कर्मत्वम् अनुक्तं स्यात्। कुतः? चन्द्रस्य मुखे विशेषणत्वं न स्यात्, चन्द्रस्य मुखे विशेषणत्वं न स्यात्। अतः चन्द्र इव मुखं दृश्यते इत्यत्र दृश्यते इति कर्मणि, अतः मुखशब्दस्य कर्मत्वम् उक्तं, तथापि चन्द्रशब्दस्य कर्मत्वं न उक्तम्। अतः चन्द्रशब्दात् किं स्यात्? द्वितीया विभक्तिः स्यात्। चन्द्रम् इव मुखं दृश्यते इति प्रयोगापत्तिः स्यात्। द्वितीयस्थले तु चन्द्रम् इव मुखं पश्यामि इत्यत्र पश्यामि किमुक्तं? पश्यामि इति तिङ् कर्ता एव उक्तः, मुखस्य कर्मत्वम् अनुक्तम्। अतः मुखशब्दात् द्वितीया भवति। तद्वत् मुखशब्दस्य विशेषणत्वात् चन्द्रशब्दादपि द्वितीया भवति। चन्द्रम् इव मुखं पश्यामि इति। इदानीं तु मुखं न चन्द्रः न मुखस्य विशेषणं, सादृश्ये विशेषणत्वेन अन्वितः चन्द्रः,
സാദൃശ്യേ വിശേഷണത്വേന അന്വിതഃ ചന്ദ്രഃ ഇദാനീം മുഖേ വിശേഷണത്വേന ന അന്വേതി. ചന്ദ്ര സാദൃശ്യേ വിശേഷണത്വേന അന്വേതി, അതഃ മുഖേ വിശേഷണത്വേന ന അന്വേതി. ഏകത്ര വിശേഷണത്വേന അന്വിതസ്യ അപരത്ര വിശേഷണത്വേന അന്വയോ ന ഭവതി ഇത്യുക്തത്വാത് ചന്ദ്രസ്യ മുഖവിശേഷണത്വം ന സ്യാത്. മുഖവിശേഷണത്വാഭാവേ സാമാനാധികരണ്യം ന സ്യാത്. അതഃ ചന്ദ്ര ഇവ മുഖം പശ്യാമി ഇതി തത്ര പ്രഥമ ആപത്തിഃ. ചന്ദ്രശബ്ദസ്യ ഉക്തത്വാത്, ചന്ദ്രശബ്ദസ്യ ഉക്തത്വാത് തത്ര പ്രഥമേവ സ്യാത് ചന്ദ്ര ഇവ മുഖം പശ്യാമി ഇതി. ചന്ദ്രം ഇവ മുഖം പശ്യാമി ഇതി ആവശ്യകം. തത്ര ചന്ദ്ര ഇവ മുഖം പശ്യാമി ഇതി പ്രയോഗാപത്തിഃ ഇതി ദോഷഃ. തഥാ ച ചന്ദ്രപ്രതിയോഗിക സാദൃശ്യാശ്രയോ മുഖമിതി ബോധഃ ഇത്യാഹുഃ. തന്ന ചന്ദ്ര ഇവ മുഖം ദൃശ്യത്തെ ചന്ദ്രമിവ മുഖം പശ്യാമി ഇത്യാദൗ ചന്ദ്രപദസ്യ മുഖരൂപകർമ്മ സാമാനാധികരണ്യ അഭാവാത്. മുഖശബ്ദേന സാമാനാധികരണ്യ അഭാവാത് മുഖസ്യ കർമ്മത്വേ സത്യേ സതി ചന്ദ്രസ്യാപി കർമ്മത്വം ആവശ്യകം. സാമാനാധികരണ്യ അഭാവാത് മുഖസ്യ കർമ്മത്വേ സത്യപി ചന്ദ്രസ്യ കർമ്മത്വം ന സ്യാത്. മുഖസ്യ കർമ്മത്വം അഭിഹിതേപി ചന്ദ്രസ്യ കർമ്മത്വം അഭിഹിതം ന സ്യാത്. അതഃ വൈപരീത്യേന പ്രയോഗാപത്തിഃ. ഉക്താനുക്തത്വ പ്രയുക്ത വിഭക്തി അനാപത്തേഃ ഷഷ്ട്യാപത്തേശ്ച ഷഷ്ട്യാപത്തിഃ. ചന്ദ്രസ്യ ഇവ മുഖം ദൃശ്യത്തെ ചന്ദ്രസ്യ ഇവ മുഖം പശ്യാമി ഇത്യാദി രീതിയാ ഷഷ്ട്യാപത്തിഃ. സാമാനാധികരണ്യം നാസ്തി ഇത്യുക്തം. സാമാനാധികരണ്യം നാസ്തി ഇത്യുക്തൗ തത്ര അഭേദ അന്വയഃ ന ഭവതി. സാമാനാധികരണ്യെ സത്യവ അഭേദ അന്വയഃ ഭവതി. അത്ര സാമാനാധികരണ്യ അഭാവാത് അഭേദ അന്വയോ ന ഭവതി. ഭേദാഭാവഃ കസ്യ ന ഭവതി? ഭേദാഭാവഃ നാമാർത്ഥയോഃ ന ഭവതി ഇതി വ്യുൽപ്പത്തിഃ. തഥാ ച തത്ര ശേഷഷഷ്ട്യാ കിം വക്തവ്യം സ്യാത്? മുഖമേവ ചന്ദ്രസ്യേവ മുഖം പശ്യാമി ഇതി ശേഷഷഷ്ടി ഭവതി ഇത്യപി ദോഷഃ. പരേതു പരഃ അത്ര ഗ്രന്ഥകാരേ എവ. एवञ्च इव शब्दस्य सामान्येन द्योतकत्वं वैयाकरणैः स्वीकृतम् इति प्रथमम् उक्तम्. वैयाकरणानामेव मतं प्रथमम् उक्तम्. इव इत्यस्य सादृश्यताल्पर्यग्राहकत्वम् एव ताल्पर्यग्राहकत्वं द्योतकत्वमेव इत्युक्तम्. एवमिव इत्यस्य द्योतकत्वम् उक्तम्. नैयायिकैः तु इव इत्यस्य सादृश्य वाचकत्वम् उक्तम्. इदानीं तु ग्रन्थकारेण स्वाभिप्राय उच्यते. परे तु इव शब्दस्य उपमानद्योतकत्वमेव. इव शब्दस्य न सादृश्यद्योतकत्वम् अपि तु उपमानद्योतकत्वम् एव. इव शब्दस्य उपमानद्योतकत्वम् उपमानत्वं च उपमान उपमेय उभयनिष्ठ साधारणधर्मवत्वेन ईषद परिच्छेदकत्वं तद्धर्मवत्तया परिच्छेद्यत्वं च उपमेयत्वम् उपमानद्योतकत्वम् इत्युक्तम्. तथा च उपमानद्योतकत्वप्रतिपादनाय प्रथमम् उपमान उपमेय शब्दयोः कः अर्थः इति वक्तव्यः. तत्र उच्यते उपमाने उपमेये च साधारणधर्मः वर्तते. तथा च साधारणधर्मवान् भवति उपमानं धर्मवत् भवति उपमानं साधारणधर्मवत् भवति उपमेयं च. उपमेयम् उपमानं च साधारणधर्मवत् भवति साधारणधर्मयुक्तं भवति. तादृशेन साधारणधर्मवत्वेन ईषद् परिच्छेदकत्वं किञ्चित् परिच्छेदकत्वम् अल्पपरिच्छेदकत्वम् अल्पभेदकत्वम् उपमानत्वम्. एवं साधारणधर्मवत्वेन ईषद् परिच्छेद्यत्वं भेद्यत्वम् उपमेयत्वम् इति उपमान उपमेयोः लक्षणम् उक्तम्. उपमाने उपमेये च
തുല്യമേവ സാധാരണധർമ്മः വർത്തते अतः ഉപമാനം സാധാരണധർമ്മവത് ഭവതി ഉപമേയമപി സാധാരണധർമ്മവത് ഭവതി തത്ര അല്പഭേദः വർത്തते ഉപമാന ഉപമേയോः മിഥः കിഞ്ചിത് ഭേദः വർത്തते തഥാ ച ഉപമാനനിഷ്ഠ സാധാരണധർമ്മവത്വേ കിഞ്ചിത് ഭേദകത്വം കിഞ്ചിത് സാധാരണധർമ്മവത്വേ കിഞ്ചിത് ഭേദകത്വം എത്ര വർത്തते തസ്യ ഉപമാനത്വം കിഞ്ചിത് ഭേദ്യത്വം എത്ര വർത്തते തസ്യ ഉപമേയത്വം ഇതി ഉപമാന ഉപമയ ഉഭയനിഷ്ഠ സാധാരണധർമ്മവത്വേന ഉപമാന ഉപമേയ ഉഭയനിഷ്ഠ സാധാരണധർമ്മവത്വം സാധാരണധർമ്മവത്വം ഉപമേയനിഷ്ഠം ഉപമാനനിഷ്ഠം ച ഭവതി ഉപമാനേ വർത്തते ഉപമേയേവി എപി വർത്തते താദൃശ ധർമ്മവത്വേന ഈഷത് ഇതര പരിച്ഛേദകത്വം ഈഷത് ഇതര പരിച്ഛേദകത്വം ഉപമാനസ്യ ലക്ഷണേ വാച്യേ ഈഷത് ഇതര പരിച്ഛേദകത്വം ഉപമാനേതര പരിച്ഛേദകത്വം ഉപമേയ പരിച്ഛേദകത്വം ഈഷത് ഇതര പരിച്ഛേദകത്വം ഈഷദിതര പരിച്ഛേദകത്വം ഇദാനീം അസ്മാഭിः ഉപമാനലക്ഷണം ഉച്യത്തെ അതः ഉപമാനേതര ഉപമേയ ഉപമേയ പരിച്ഛേദകത്വം കിഞ്ചിത് ഉപമേയ പരിച്ഛേദകത്വം ഉപമേയ ബോധകത്വം ഉപമാനസ്യ തദ്വത് ഉപമേയേതര ഈഷത് പരിച്ഛേദ്യത്വം ഉപമാനദൃഷ്ട്യാ ഈഷത് പരിച്ഛേദ്യത്വം ഉപമേയത്വം തഥാ ച സാധാരണധർമ്മവത്വേന ഉപമേയ അപേക്ഷയാ ഈഷത് പരിച്ഛേദകത്വം ഉപമാനസ്യ ഉപമാന ദൃഷ്ട്യാ ഈഷത് പരിച്ഛേദ്യത്വം ഉപമേയസ്യ ഇതി ഉപമാന ഉപമേയ ഭാവഃ തത്ര ഹി ഈഷത് പരിച്ഛേദകത്വം ഈഷത് ഭേദവത്വം ഇത്യുക്തം കുതഃ ഇതി ചേത് യത്ര ഹി സർവം തുല്യം ഭവതി തത്ര ഉപമാ നാസ്തി തത്ര ഉപമാനോപമേയ ഭാവഃ വക്തും ന ശക്യത്തെ യത്ര ഉപമേയത്വേന അഭിമതസ്യ ഉപമാനത്വേന അഭിമതസ്യ ച ഭേദഃ കോപി നാസ്തി തർഹി തത്ര തയോः സാദൃശ്യം വക്തും ന ശക്യത്തെ ഉപമാനോപമേയ ഭാവഃ വക്തും ന ശക്യത്തെ ഗൗः ഇവ ഇതി ന ഉച്യത്തെ അശ്വഃ അശ്വ ഇവ ഇതി ന ഉച്യത്തെ സർവഥാ തുല്യമേവ ഭവതി യദി സർവഥാ തുല്യമേവ ഭവതി തത്ര ഉപമാനോപമേയ ഭാവഃ വക്തും ന ശക്യത്തെ ഇതി ഉപമാനത്വം ന ഭേദഘടിതമിത്യഭിപ്രായഃ വർത്തത്തെ തദസ്തു തദ്വത് യത്ര സർവഥാ ഭേദ ഏവ തത്രാപി ഉപമാനോപമേയ ഭാവഃ വക്തും ന ശക്യത്തെ ഇതി യത്ര സർവഥാ ഭേദഃ തത്രാപി ഉപമാനോപമേയ ഭാവഃ വക്തും ന ശക്യത്തെ തത്രാപി ഉപമാ നാസ്തി ഗൗः അശ്വ ഇവ ഇത്യുച്യത്തെ ഗൗः അശ്വ ഇവ കദാപി ന സംഭവതി തത്ര ഏന കേനാപി മാർഗേണ സാദൃശ്യം നാസ്തി തത്രാപി ഉപമാ വക്തും ന ശക്യത്തെ ഏവഞ്ച യത്ര സർവപ്രകാരേണ സാദൃശ്യം നാസ്തി തത്ര ഉപമാ വക്തും ന ശക്യത്തെ യത്ര പൂർണ്ണം സാദൃശ്യം വർത്തത്തെ ഭേദോ നാസ്തി തത്രാപി ഉപമാ വക്തും ന ശക്യത്തെ അതയേവ ഉപമേയാപേക്ഷയാ കിഞ്ചിത് ഭേദകത്വം ഉപമാനസ്യ ഉപമാനാപേക്ഷയാ കിഞ്ചിത് ഭേദകത്വം ഉപമേയേ ഇത്യുക്തം സാധാരണധർമ്മ സംബന്ധസ്യ അതസ്തു തത്ര ഉപമാനാനി സാമാന്യവചനൈഃ ഇതി സൂത്രേപി ഇദമുക്തം ഉപമാനാനി സാമാന്യവചനൈഃ ഇതി സൂത്രേ മാനശബ്ദസ്യ ഉപമാന ഇത്യത്ര മാനശബ്ദഃ വർത്തते തത്ര മാനശബ്ദസ്യ ഭേദവത്വം പരിച്ഛേദകത്വം അർത്ഥഃ മാനശബ്ദസ്യ ഭേദവത്വം പരിച്ഛേദകത്വം അർത്ഥഃ അതഃ യത്ര മാനശബ്ദസ്യ അനിർജ്ഞാതസ്യ വസ്തുനഃ ജ്ഞാനാർത്ഥം മാനശബ്ദഃ പ്രയുജ്യത്തെ അജ്ഞാതസ്യ
वस्तुनः मानार्थं बोधार्थं ज्ञानार्थं मानशब्दः प्रयुज्यते मानशब्दः वर्तते उपमानं यत्र मानशब्दः तथा च गोसदृशो गवयः इत्युच्यते गोसदृशः गवयः इत्युक्तौ गौः निर्ज्ञातः गोः ज्ञानं वर्तते गवयस्तु अनिर्ज्ञातः गवयः अनिर्ज्ञातः गवयस्य ज्ञानम् इदानीं वर्तते अतः गोसदृशो गवयः इत्युच्यते अनिर्ज्ञातस्य गवयशब्दस्य ज्ञानार्थं गोसदृशः गवयः इति उच्यते तथा च सादृश्यं भेदघटितमेव भवति इत्यतः यत्र सम्पूर्णं भेदः तत्र उपमा नास्ति यत्र सादृश्यमेव नास्ति तत्रापि उपमा नास्ति अतएव ईषद् भेदकत्वम् ईषद् भेद्यम् ईषद् भेदकम् इति च तयोर्मिथः भेदः उक्तः साधारणधर्मसम्बन्धश्च क्वचिद् विशेष्यतया अन्वेति क्वचिद् विशेषणतया साधारणधर्मः अत्र चन्द्रैव मुखम् इत्यस्य आह्लादकत्वं साधारणधर्मत्वेन उच्यते एतादृशः साधारणधर्मः क्वचिद् विशेष्यतया उच्यते क्वचिद् विशेषणतया उच्यते क्वचिद् उदाहरणेषु विशेष्यतया भासते क्वचिद् उदाहरणेषु तु विशेषणतया भासते एवञ्च चन्द्र इव आह्लादकं मुखम् इत्यादौ आह्लादक उपमानभूत चन्द्राभिन्नम् आह्लादकं मुखम् इति बोधः एवञ्च चन्द्र इव आह्लादकं मुखम् इत्युच्यते चन्द्र इव आह्लादकं मुखम् इत्युच्यते चन्द्र तत्र आह्लादक साधारणधर्मः आह्लादकत्वं साधारणधर्मः उपमानभूतः यः चन्द्रः तत्र यद् आह्लादकत्वं तदभिन्न आह्लादकत्वं कुत्र वर्तते मुखेऽपि वर्तते चन्द्रे यः यद् आह्लादकत्वं तादृश आह्लादकत्वं तदभिन्न आह्लादकत्वं मुखेऽपि वर्तते इत्यतः चन्द्र इव आह्लादकं मुखम् इत्यादौ आह्लादक उपमानभूतः यः चन्द्रः तदभिन्न आह्लादकं मुखम् इति एवञ्च तत्र मुखस्य प्राधान्यं मुखस्य चन्द्रस्य च प्राधान्यं मुखस्य चन्द्रस्य च प्राधान्यम् इत्यतः आह्लादकत्वं साधारणधर्मः विशेषणतया बोध्यते विशेषणतया भासते अन्यमुदाहरणं चन्द्र इव मुखम् आह्लादकम् इत्यादौ च उपमानभूतचन्द्रकर्तृक आह्लादाभिन्नो मुखकर्तृक आह्लाद इति बोधः एवञ्च कस्य प्राधान्यम् आह्लादस्य प्राधान्यं मुख चन्द्र इव मुखम् आह्लादयति इत्यादौ उपमानभूतः यः चन्द्रः तत्कर्तृक यः आह्लादः तदभिन्नः आह्लादः मुखे वर्तते इति मुखस्य चन्द्रस्य च अप्राधान्यम् आह्लादस्य च प्राधान्यम् इति आह्लादः विशेष्यत्वेन अन्वेति साधारणधर्मः कुत्रचित् विशेषणत्वेन अन्वेति अन्यत्र विशेष्यत्वेन अन्वेति अन्यत्र तु विशेषणत्वेन अन्वेति तिङन्तक्रियायोगे विशेषणत्वेन अन्वेति आह्लादयति इति द्वितीये उदाहरणे तिङन्तक्रियायोगे विशेषणत्वेनैव अन्वेति विशेष्यत्वेन अन्वेति मुखचन्द्रयोः विशेषणत्वं तिङन्तक्रियायोगे विशेष्यत्वेनैव अन्वेति एवञ्च इव इति निपातस्य अर्थः उक्तः नैयायिकानां मतं च निषिद्धं नैयायिकानां मते तु
कुत्र दोषः? नैयायिकानां मते मुख इव चन्द्रः, मुखम् इव चन्द्रमिव मुखं पश्यामि, चन्द्र इव मुखं दृश्यते इत्यादौ वैपरीत्यं स्यात्। चन्द्रस्यैव मुखं दृश्यते इति षष्ठीप्रयोगापत्तिः इत्यादिरीत्या नैयायिकमतं च निषिद्धं। ग्रन्थकर्तृमते तु उपमानद्योतकत्वमेव इव शब्दस्य न तु सादृश्यद्योतकत्वम्। एवञ्च मतत्रयं सामान्येन वैयाकरणानां मते सादृश्यद्योतकत्वम् इव इति निपातस्य। नैयायिकानां मते सादृश्यवाचकत्वम् इवेति निपातस्य। ग्रन्थकर्तृमते उपमानद्योतकत्वम् इव इति निपातस्य। इदानीं नञर्थः उच्यते। नञ् द्विविधः पर्युदासः प्रसज्य प्रतिषेधश्च। अत्र प्रथमं तावत् सामान्येन किञ्चित् वक्तव्यं भवति। नञ् तावत् द्विप्रकारकाः, पर्युदासः प्रसज्य प्रतिषेधः इति। तत्र किञ्चित् उच्यते, द्वौ नञौ समनुख्यातौ पर्युदासप्रसज्यकौ। द्वौ नञौ समनुख्यातौ प्रसिद्धौ, द्वौ नञौ प्रसिद्धौ, कौ तौ पर्युदासप्रसज्यकौ। प्रसज्यक इति एकदेशनिर्देशः, प्रसज्यप्रतिषेधः इत्यर्थः। तथा च पर्युदासः प्रसज्यप्रतिषेधः इति द्वौ नञौ प्रसिद्धौ स्तः, प्रसिद्धौ भवतः। तत्र पर्युदाससदृशग्राही प्रसज्यस्तु निषेधकृत्। पर्युदासः सदृशग्राही, सादृश्यं पर्युदासेन बोधयति। तद्भिन्नत्वे सति तत्सदृशः इत्यर्थस्य द्योतकत्वं पर्युदासे वर्तते। पर्युदासः सदृशग्राही, सादृश्यमेव पर्युदासेन द्योत्यते। तद्भिन्नत्वे सति तत्सदृशः इति। प्रसज्यप्रतिषेधः प्रतिषेधकृत्, अदेव प्रसज्यप्रतिषेधः इत्युच्यते। प्रतिषेधकृत् प्रसज्यप्रतिषेधः इत्युच्यते। प्रथमं विधाय तदनन्तरं प्रतिषेधः उच्यते इत्येतदेव प्रसज्यप्रतिषेध इत्यस्य अर्थः। प्रथमं प्रसज्य प्रसक्तिम् उक्त्वा ततपश्चात् निवर्तते, निषेधः उच्यते इति प्रसज्यप्रतिषेधः। प्राधान्यं तु विधेर्यत्र प्रतिषेधे अप्रधानता पर्युदासस्य विज्ञेयो यत्र उत्तरपदेन नञ्। प्राधान्यं विधेयस्य प्राधान्यं, निषेधस्य तु अप्राधान्यं। विधेयस्य प्राधान्यं, निषेधस्य अप्राधान्यं। किञ्च उत्तरपदेन यत्र नञ् अन्वेति सः पर्युदासः। तथा च पर्युदासस्य इदं लक्षणम्। उत्तरपदेन नञ् यत्र अन्वेति तत्र पर्युदासः। तत्र विधेरेव प्राधान्यं, निषेधस्य प्राधान्यं नास्ति। उत्तरपदेन नञ् अन्वेति विधेरेव प्राधान्यं, प्रतिषेधस्य अप्राधान्यमेव। तत्र पर्युदास नञ्। प्रसज्यप्रतिषेधे तु विधेः अप्राधान्यं, निषेधस्य प्राधान्यं तदुच्यते। अप्राधान्यं विधेर्यत्र प्रतिषेधे प्रधानता। प्रतिषेधः प्रधानं भवति, विधिः अप्रधानं भवति। प्रसज्यप्रतिषेधोऽयं क्रियया सह यत्र नञ् क्रियया अन्वेति। एवञ्च पर्युदासः सदृशग्राही। प्रथमं पर्युदासः तद्भिन्नत्वे सति तत्सदृशः इत्यर्थस्य बोधकः। पर्युदासे विधेरेव प्राधान्यं, निषेधस्य प्राधान्यं नास्ति। किञ्च पर्युदासे उत्तरपदेन नञ् अन्वेति। उत्तरपदेन अन्वयात् उत्तरपदेन सह समासोऽपि भवति। एवं लक्षणम्।
प्रसज्यप्रतिषेधस्तु प्रसज्यप्रतिषेधेन तु प्रतिषेध एव उच्यते। प्रतिषेधस्य प्राधान्यं विधेः प्राधान्यं नास्ति, अतः प्रसज्य प्रतिषेधः इत्युच्यते। प्रसज्य क्रियागुणौ तदनन्तरं प्रतिषेधः क्रियते इति भाष्यकारेण उक्तं। प्रसज्य तदनन्तरं प्रतिषेधः, अतः प्रतिषेधस्यैव प्राधान्यं विधेः प्राधान्यं नास्ति। किञ्च नान्य उत्तरपदेन अन्वेति, न उत्तरपदेन अन्वेति, क्रियया सह अन्वेति, नान्य क्रियया अन्वेति। पर्युदासनान्य क्रिय प्रसज्यप्रतिषेधनान्य क्रियया अन्वेति, पर्युदासनान्य तु उत्तरपदेन अन्वेति। तदनन्तरम् उच्यते नान्यद्विधः पर्युदासः प्रसज्यप्रतिषेधश्च। तत्र आरोपविषयत्वं नञ्पर्युदासद्योत्यम्, आरोपविषयत्वं नञ्पर्युदासद्योत्यम्, आरोपविषयत्वं नञ्पर्युदासस्य पर्युदासस्य अर्थः द्योत्य अर्थः नञः नञ्पर्युदास आरोपविषयत्व द्योतकत्वं च नञः समभिव्याहृत खडादिपदानाम् आरोपित प्रवृत्तिनिमित्त बोधकत्वे ताल्पर्यग्राहकत्वं। नञः आरोपविषयत्व द्योतकत्वं च, नञ आरोपविषय द्योतकः, नञः आरोपविषय द्योतकत्वं च वक्ष्यमाणप्रकारेण भवति। केन प्रकारेण? नञ् समभिव्याहृत खडादिपदानां, नञ् समभिव्याहृत खडपदम्, अखडः न खडः अखडः, न ब्राह्मणः अब्राह्मणः इत्यादिरीत्या नञ् समभिव्याहृतपदं खडपदं ब्राह्मणपदम् इत्यादिकं। नञ् समभिव्याहृत खडादिपदानाम् आरोपितप्रवृत्तिनिमित्तत्वं, प्रवृत्तिनिमित्तत्वं ब्राह्मण इत्यत्र प्रवृत्तिनिमित्तत्वं ब्राह्मणत्वं, खडः इत्यत्र प्रवृत्तिनिमित्तत्वं खडत्वं, जातेः प्रवृत्तिनिमित्तत्वं वर्तते। अतः तस्य प्रवृत्तिनिमित्त बोधकत्वं, बोधकत्वं तत्र बोधकत्वे ताल्पर्यग्राहकत्वं, ताल्पर्यग्राहकत्वं, ताल्पर्यग्राहकत्वं नञः प्रवृत्तिनिमित्त तत्र समभिव्याहृत खडादिपदानाम् आरोपितप्रवृत्तिनिमित्तत्वं तत्पदस्य एव वर्तते। आरोपितप्रवृत्तिनिमित्तत्वं न खडः अखडः इति उच्यते। तत्र अखड इत्यनेन खडशब्दस्यैव आरोपित खडः इति आरोपित खडत्ववान् इति प्रवृत्तिनिमित्तस्य आरोपितत्वं वर्तते। अब्राह्मणः इत्युक्तौ ब्राह्मणपदे एव ब्राह्मणपदस्यैव आरोपितब्राह्मणत्ववान् इत्यर्थः वर्तते। आरोपितब्राह्मणत्ववान् इत्यर्थः ब्राह्मणपदस्य एव वर्तते। तत्र नञ् तु ताल्पर्यग्राहकः, ब्राह्मणपदस्य एव ब्राह्मणप्रवृत्तिनिमित्तवान् इत्यर्थः वर्तते इत्यत्र ताल्पर्यग्राहकत्वं, ताल्पर्यग्राहकत्वं तदेव द्योतकत्वं, द्योतकत्वं कस्य वर्तते? नञ् पदस्य वर्तते। तदेव उच्यते आरोपविषयद्योतकत्वं च नञः आरोपितविषयद्योतकत्वं च कीदृशं भवति? समभिव्याहृत, नञ् समभिव्याहृत खडादिपदानां, नञ् समभिव्याहृत खडादिपदानां न खडः अखडः, न ब्राह्मणः अब्राह्मणः, न अश्वः अनश्वः इत्यादौ आरोपितप्रवृत्तिनिमित्तत्वबोधकत्वं तत्तत्पदानामेव खडपदस्य एव आरोपितप्रवृत्तिनिमित्तद्योतकत्वम्, आरोपितखडत्वद्योतकत्वं, ब्राह्मणपदस्य एव आरोपितब्राह्मणत्वद्योतकत्वम्, अश्वपदस्य एव आरोपित अश्वप्रवृत्तिनिमित्त बोधकत्वं, तस्य किमेव ताल्पर्यग्राहकत्वमेव कस्य? नञ् इति पर्युदासस्य इति। ताल्पर्यग्राहकत्वं प्रवृत्तिनिमित्तत्वं खडत्व ब्राह्मणत्वादि, तस्मात्
अब्राह्मणः इत्युक्तौ आरोपितब्राह्मणत्ववान् क्षत्रियादिः इति बोधः। अब्राह्मणः इत्युक्तौ आरोपितब्राह्मणत्ववान् क्षत्रियः। अब्राह्मणः इत्युक्तौ आरोपितब्राह्मणत्ववान् क्षत्रियादिः इत्यर्थः। आरोपितब्राह्मणत्ववान् भवति। अयं वस्तुतः न ब्राह्मणः, वस्तुतः न ब्राह्मणः, क्षत्रियो भवति अथवा अन्यः मनुष्यः भवति। तत्र अब्राह्मणः इति उच्यमाने आरोपितब्राह्मणत्वं तस्मिन् वर्तते। आरोपितब्राह्मणत्ववान् अयं भवति क्षत्रियः इत्यर्थः सिद्ध्यति। अत एव उत्तरपदार्थप्राधान्यं नञ् तत्पुरुषस्येति प्रवादः सङ्गच्छते। अत एव नञ् पदस्य ताल्पर्यग्राहकत्वादेव उत्तरपदस्य ब्राह्मणपदस्य अब्राह्मण इत्यत्र उत्तरपदस्य ब्राह्मणपदस्य आरोपितब्राह्मणत्ववान् इत्यर्थः स्वीकारादेव। एवञ्च अब्राह्मणः इत्यत्र ब्राह्मणपदस्य आरोपितब्राह्मणत्ववान् इत्यर्थः। आरोपितब्राह्मणत्ववान् इत्यर्थः। नञ् पदस्य तादृशार्थ द्योतकत्वं तादृशार्थ ताल्पर्यग्राहकत्वम् इति सिद्धान्तः। तादृशसिद्धान्तस्वीकारादेव नञ् समासस्य उत्तरपदार्थप्राधान्यं सिद्ध्यति इति। तत्र समासानां लक्षणे पूर्वपदार्थप्रधानः अव्ययीभावः, उत्तरपदार्थप्रधानः तत्पुरुषः, अन्यपदार्थप्रधानः बहुव्रीहिः, उभयपदार्थप्रधानः द्वन्द्वः इत्युच्यते। तथा च तत्पुरुषसमासस्य उत्तरपदार्थप्राधान्यम् आवश्यकम्। नञ् इति सूत्रेण नञ् समासः विधीयते। नञ् इति सूत्रेण नञ् समासः उच्यते। नञ् समासोऽपि तत्पुरुषसमासः एव। अतः तत्रापि किम् आवश्यकम्? उत्तरपदार्थप्राधान्यम् आवश्यकम्। तत्र नञः एवंविध ताल्पर्यद्योतकत्वं न उच्यते। नञः द्योतकत्वं न उच्यते। नञः वाचकत्वमेव उच्यते। तर्हि अब्राह्मणः इत्यस्मात् ब्राह्मणभेदस्यैव प्रतीतिः स्यात्। ब्राह्मणभेदस्यैव प्रतीतिः, ब्राह्मणभिन्नः इत्यर्थप्रतीतिरेव स्यात्। तथा च नञः एव प्राधान्यं स्यात्। अस्माकं तु अत्र उत्तरपदार्थप्राधान्यम् आवश्यकं, ब्राह्मणपदस्य प्राधान्यम् आवश्यकम्। तत् कथं सिद्ध्यति? ब्राह्मणपदस्यैव आरोपितब्राह्मणत्ववान् इत्यर्थः उच्यते। अतः अत्र उत्तरपदस्य ब्राह्मणपदस्यैव किं भवति? प्राधान्यं भवति इति नञ् तत्पुरुषस्य उत्तरपदार्थप्राधान्यं सिद्ध्यति। किमुक्तं तत्र? तत्पुरुषसमासस्य उत्तरपदार्थप्राधान्यम् आवश्यकम् इत्यतः तत्पुरुषसमासे अन्तर्भूतस्य नञ् समासस्यापि उत्तरपदार्थप्राधान्यम् आवश्यकम्। तत्र उत्तरपदं ब्राह्मणपदं, वस्तुतः तत्र ब्राह्मणपदस्य प्राधान्यं नास्ति। तथापि ब्राह्मणशब्दस्य इदानीं कोऽर्थः? आरोपितब्राह्मणत्ववान् इत्यर्थः। नञ् तु तत्र केवलं ताल्पर्यग्राहक एव। अतः नञः प्राधान्यं नास्ति। उत्तरपदस्य ब्राह्मणशब्दस्यैव आरोपितब्राह्मणत्ववान् इत्यर्थस्वीकारात् उत्तरपदस्य ब्राह्मणशब्दस्यैव प्राधान्यं। ब्राह्मणशब्दस्यैव प्राधान्यात् नञ् समासस्य उत्तरपदार्थप्राधान्यं सिद्ध्यति। यदि नञ पर्युदासस्य ताल्पर्यग्राहकत्वं न उच्यते, नञ् पर्युदास नञ् इत्येतद् यदि भेदवाचकः स्यात् तर्हि अब्राह्मण इत्यस्य ब्राह्मणभिन्न इत्येव अर्थः स्यात्। तथा च नञः एव प्राधान्यं स्यात्, उत्तरपदस्य ब्राह्मणशब्दस्य तु प्राधान्यं न स्यात् इति अब्राह्मणशब्दात् तत्र नञ् समासस्य उत्तरपदार्थप्राधान्यं न सिद्ध्यति इति दोषः।